तमर्चयित्वा विधिवद्विधिज्ञः तपोधनं मानधनाग्रयायी विशाम्पतिर्विष्टरभाजमारात् कृताञ्जलिः कृत्यविदित्युवाच पदविभागः तम् अर्चयित्वा विधिवत् विधिज्ञः तपोधनं मानधनाग्रयायी विशाम्पतिः विष्टरभाजम् आरात् कृताञ्जलिः कृत्यवित् इति उवाच। एवं पदविभागः। तो पूर्वतने श्लोके उक्तमस्ति सः महाराजः मुत्तिकापात्रेण अर्घ्यं निधाय तस्य स्वागतं कृतवान् इति। इत्युक्ते अर्घ्यपाद्यादिकं दत्वा स्वागतं करणीयम् इति विधिः क्रमः अस्ति। सः विधिं सम्यक् जानाति, अतः सः राजा अस्ति विधिज्ञः। विधिज्ञः सः अस्ति। सः तं विधिवत् अर्चयित्वा विधिवत् विधिपूर्वकं यथा क्रमः अस्ति तेनैव क्रमेण तस्य अर्चनं कृतवान्। अर्चनम् इत्युक्ते एवं घण्टां गृहीत्वा इत्यर्थः न, गौरवदानम् इत्यर्थः। अर्घ्यं पाद्यं सर्वं दत्वा तस्य सम्माननं कृतवान्। अतः तं विधिवत् अर्चयित्वा कः एषः विधिज्ञः राजा। तं कम् इति चेत् तं तपोधनं, सः कौत्सः यः अस्ति सः तपोधनं। तपः एव यस्य धनं सः तपोधनः। तस्य समीपे धनमेव नास्ति। धनमस्ति चेत् किमर्थम् अत्र याचितुम् आगच्छति सः? अतः सः तपोधनः। तं तपोधनं एषः रघुमहाराजः। कीदृशः रघुमहाराजः? तस्य पुनः विशेषणमस्ति मानधनाग्रयायी। सः तपोधनः, एषः मानधनः। मानधनः केवलं न, मानधनानाम् अग्रयायी, अग्रणीः। मानधनाः ये सन्ति तेषाम् अग्रे एषः गच्छति, नाम तेषां श्रेष्ठः इत्यर्थः। मानधनाग्रयायी, मानधनानां सर्वेषाम् अग्रे गच्छति, नाम अग्रे तिष्ठति सः। मानधनाग्रयायी अस्ति तादृशः रघुमहाराजः। स कौत्सः तपोधनः, एषः मानधनः केवलं न, मानधनाग्रयायी अस्ति तादृशः रघुमहाराजः। रघुमहाराजः कीदृशः इति चेत् अग्रे उक्तमस्ति विशाम्पतिः। विशाम्पतिः नाम नरपतिः। विट् शब्दस्य मनुष्यः इत्यपि अर्थः। विशाम्पतिः नाम नरपतिः, राजा। विशाम्पतिः विधिवत् तस्य अर्चनं कृतवान्। अर्चनं कृत्वा अनन्तरं किं कुर्वन्ति? कोऽपि गृहम् आगच्छति चेत् आगच्छतु इति वदामः, अर्घ्यं पाद्यं दद्मः, अन्तः आगच्छति, अनन्तरं किं कुर्मः? गच्छतु इति वदामः वा? किं कुर्मः अनन्तरम्? आसने उपविशतु इति वदामः। सः विष्टरभाक् अभवत्। विष्टरं नाम आसनं, विष्टरभाक् नाम आसनं सः गृहीतवान्। विष्टरं भजति इति विष्टरभाक्। सः आसनं सेवितवान्, नाम आसने उपविष्टवान्। रघुमहाराजः अर्घ्यं पाद्यं दत्त्वा अन्तः आहूतवान्। सः आगतवान्, आसने उपविशतु इति आसनं दर्शितवान्। सः आसने उपविष्टवान्, विष्टरभाक् अभवत्। तं विष्टरभाजम् इति द्वितीयविभक्ति। विष्टरभाक्, विष्टरभाजौ, विष्टरभाजः इति रूपाणि। द्वितीयविभक्तौ विष्टरभाजं नाम आसने उपविष्टं। विष्टरभाजं तम् आरात् कृताञ्जलिः भूत्वा। आरात् इति एकम् अव्ययम्।
आरात् इत्यस्य अर्थः आरात् दूरसमीपयोः। दूरम् इत्यर्थेपि अस्ति, समीपे इत्यर्थेपि अस्ति। अत्र समीपे एषः कौत्सः आगत्य आसन्दे उपविष्टवान्, तस्य समीपे स्थित्वा आरात्, तस्य समीपे स्थित्वा कथं स्थितवान् सः? कृताञ्जलिः, अञ्जलिबन्धनं कृत्वा स्थित्वा कृताञ्जलिः। कृताञ्जलिः सः राजा। पुनः राजा कीदृशः इति चेत् कृत्यवित्, कृत्यं जानाति, किं कार्यं करणीयम् इति सम्यक् जानाति, तदृशः राजा, तादृशः राजा रघुः। कृत्यवित् इति उवाच, एवम् उक्तवान्। पुनः एकवारम् अन्वयं वदामि। तं तपोधनं, तं तपोधनं, तपोधनम् इति अग्रे अस्ति, तं तपोधनं कौत्सं विधिवत् अर्चयित्वा, विधिवत् विधिपूर्वकम् अर्चयित्वा सम्मान्य, विधिज्ञः मानधनाग्रयायी, यः सम्यक् विधिं जानाति तादृशः। मानधनाग्रयायी, मानधनानां सर्वेषाम् अग्रे यः गण्यते तादृशः। मानधनाग्रयायी विशाम्पतिः। विष्टरभाजं तं, यदा सः विष्टरभाक् अभवत्, आसने उपविष्टः अभवत्, आसने उपविष्टं तम् आरात्, तस्य समीपे कृताञ्जलिः, कृताञ्जलिः भूत्वा अञ्जलिबन्धनं कृत्वा, कृत्यवित्, पुनः तस्य एकं विशेषणं, कृत्यवित् विशाम्पतिः, इत्थम्, इत्थम् इति नास्ति, इति उवाच। एवं प्रकारेण सः उक्तवान्। अन्वये अकस्मात् द्वित्राः शब्दाः इतस्ततः भवन्ति चेत् कापि चिन्ता करणीया नास्ति, तात्पर्यं सम्यक् गृहीतव्यं। ज्ञातम् अभवत् वा? तर्हि तं तपोधनं विधिवत् अर्चयित्वा, विधिज्ञः मानधनाग्रयायी विशाम्पतिः, तो कृत्यवित् विशाम्पतिः, आरात् विष्टरभाजम् आरात् कृताञ्जलिः, कृत्यवित्, कृत्यवित् आगतवान् चित्रमेव इति उवाच, अनेन प्रकारेण उक्तवान्। स्पष्टमभवत् वा? छन्दसाम् अनुसारेण शब्दान् योजयितुं यं कमपि शब्दं यत्र कुत्रापि नयन्ति कवयः। अस्माभिः किञ्चित् कष्टेन अन्वयरचना करणीया, तात्पर्ये कोऽपि क्लेशः न भवति। तर्हि एकवारं पठामः। तर्हि अर्थं कृत्यं यः वेत्ति, वेत्ति नाम जानाति, कृत्यं नाम करणीयं कार्यं, किं कार्यं करणीयम् इति जानाति, विशेषणम्। कृत्यवित् विशाम्पतिः राजा इत्थम् इति उवाच, एवम् उक्तवान्। एकवारं पठामः। तर्हि तमर्चयित्वा विधिवद् विधिज्ञः तपोधनं मानधनाग्रयायी विशाम्पतिर्विष्टरभाजमारात् कृताञ्जलिः कृत्यविदित्युवाच। अप्यग्रणीर्मन्त्रकृतां ऋषीणाम् कुशाग्रबुद्धे कुशली गुरुस्ते यतस्त्वया ज्ञानमशेषमाप्तम् लोकेन चैतन्यमिवोष्णरश्मेः। पदविभागः अपि अग्रणीः मंत्रकृतां ऋषीणां कुशाग्रबुद्धे कुशली गुरुः ते
ಯತಃ ತ್ವಯಾ ಜ್ಞಾನಂ ಅಶೇಷಂ ಆಪ್ತಂ ಲೋಕೇನ ಚೈತನ್ಯಂ ಇವ ಉಷ್ಣರಶ್ಮಿಃ इति पदविभागः। रघुमहाराजः कौत्सम् उद्दिश्य प्रश्नं करोति। सः वदति कुशलं वा भवतः कुशलं वा इति न पृच्छति। सामान्यतः एपि गृहम् आगच्छन्ति चेत् सः कुशली अस्ति, आगतवान् वयं जानीमः, गृहे सर्वे कुशलिनः सन्ति वा इति पृच्छन्ति किल। तेषां पृच्छन् अस्ति भवतः गुरुः कुशली अस्ति वा इति प्रथमं पृच्छति। स पृच्छन् अस्ति हे कुशाग्रबुद्धे। कुशं दृष्टवन्तो वा? कुशः दर्भः, कुशस्य अग्रभागः अत्यन्तं तीक्ष्णः भवति। कुशाग्रः अत्यन्तं तीक्ष्णः भवति। यस्य बुद्धिः तथा तीक्ष्णा अस्ति सः उच्यते कुशाग्रबुद्धिः। एषः कौत्सः निश्चयेन कुशाग्रबुद्धिः अस्ति। किमर्थं? गुरुदक्षिणां प्राप्तुं मम समीपम् आगतवान् अस्ति। राजा चिन्तितवान् एषः कुशाग्रबुद्धिः अस्ति। अतः तमुद्दिश्य प्रश्नं कुर्वन् अस्ति। हे कुशाग्रबुद्धे, बुद्धिमन् इति सम्बोधनं। हे कुशाग्रबुद्धे, ते गुरुः कुशली। अत्र ते नाम तव इत्यर्थः। तव गुरुः कुशली अस्ति वा? कः गुरुः? तव गुरुः इति चेत् वरतन्तुमहर्षिः, वयं जानीमः। अत्र एकं विशेषणमस्ति। मन्त्रकृतां ऋषीणाम् अग्रणीः। तव गुरुः यः अस्ति सः ये ऋषयः सन्ति, ये च ऋषयः मन्त्रान् कुर्वन्ति, मन्त्राणां विरचनं कुर्वन्ति, मन्त्रकृतः। वस्तुतः अस्माकं परम्परायां मन्त्रं कोऽपि लिखति इति नास्ति। मन्त्रं तपसा एते पश्यन्ति। अतः ऋषयः मन्त्रद्रष्टारः। अत्र मन्त्रकृत् इत्यस्ति, तस्य तात्पर्यं तु मन्त्रद्रष्टा इत्यर्थः। तव गुरुः सः कीदृश इति चेत् मन्त्रकृतां ऋषीणाम् अग्रणीः। ये मन्त्रान् कृतवन्तः, मन्त्रान् दृष्टवन्तः, तादृशानां ऋषीणाम् अग्रणीः, अग्रगण्यः। मन्त्रद्रष्टॄणां ऋषीणाम् अग्रगण्यः भवतः गुरुः वरतन्तुमहर्षिः अस्ति। अपि सः कुशली? सः कुशली अस्ति वा इति प्रश्नः। अत्र एकः विशेषः। प्रश्नस्य आरम्भे किमस्ति? अपि। अपि इति एकम् अव्ययम्। सामान्यतः अपि इति वयं कस्मिन् अर्थे वदामः? अहं चायं पिबामि, काफी अपि पिबामि, अहं सत्यं वदामि, असत्यमपि वदामि, तथा वदामः कदाचित्। किन्तु अपि शब्दः वाक्यस्य आदौ प्रयुक्तः चेत् प्रश्नार्थकत्वं भवति। अपि कुशलं? कः अर्थः? कुशलं वा? कुशलं किम् इति प्रश्नः। अपि। अतः कोऽपि नागतः। अपि आगच्छति इत्युक्ते कः अर्थः? आगच्छति किम् इत्यर्थः। अतः अपि शब्दः आदौ प्रयुक्तः चेत् प्रश्नार्थकत्वं भवति। अतः भवतः गुरुः अपि कुशली इत्युक्ते कुशली अस्ति वा? कुशली किम् इत्यर्थः। मन्त्रकृतां ऋषीणाम् अग्रणीः ते गुरुः अपि कुशली इति प्रथमं वाक्यं। द्वितीयं वदन् अस्ति येन यतस्त्वया ज्ञानमशेषमाप्तं चैतन्यमिमोष्णरश्मेः लोकेन। किमर्थं पृच्छन् अस्मि इति चेत् भवान् अशेषं ज्ञानं प्राप्तवान् अस्ति। कस्मात् प्राप्तवान् अस्ति? वरतन्तुमहर्षेः सकाशात्। यतः नाम यस्मात् इत्यर्थः। यस्मात् त्वया अशेषं ज्ञानम् आप्तमस्ति। यस्मात् जनात् त्वया अशेषं ज्ञानम् आप्तं प्राप्तम् अस्ति। सः गुरुः कुशली वा?
तत् कथम् आप्तम् इत्यस्य एका उपमा दत्ता अस्ति। लोकेन उष्णरश्मेः चैतन्यम् इव। लोकः नाम सम्पूर्णः लोकः। लोकस्तु भुवने जने इति अमरकोशः अस्ति, मनुष्याः इत्यपि अर्थः अस्ति। मनुष्याः प्रातःकाले उष्णरश्मेः चैतन्यं प्राप्नुवन्ति। उष्णरश्मिः नाम कः? सूर्यः। सर्वे रात्रौ अत्यन्तं श्रान्ताः सन्तः निद्रां कृतवन्तः भवन्ति। प्रातःकाले यदा सूर्योदयः भवति सर्वेपि मनुष्याः चैतन्यं प्राप्नुवन्ति। उष्णरश्मेः लोकः चैतन्यं प्राप्नोति। सूर्योदयः न भवति चेत् वयं शयनं कृतवन्तः एव भवामः, किन्तु इदानीं सूर्योदयः जातः चेदपि उत्थानं न कुर्वन्ति, सा कथा भिन्ना अस्ति। किन्तु सूर्यात् लोकः यथा चैतन्यं प्राप्नोति तथा भवान् गुरोः सकाशात् अशेषं ज्ञानम् आप्तवान् अस्ति। सः गुरुः कुशली वा? यस्मात् त्वया सूर्यात् लोकेन चैतन्यमिव अशेषं ज्ञानम् आप्तमस्ति, सः भवतः गुरुः कुशली वा इति पृच्छन् अस्ति। अन्वयं वदामि एकवारं। हे कुशाग्रबुद्धे, मंत्रकृतां ऋषीणाम् अग्रणीः ते गुरुः अपि कुशली। कुशली किं? कुशली वा इत्यर्थः। अपि कुशली। अनन्तरं यतः त्वया उष्णरश्मेः चैतन्यम् उष्णरश्मेः लोकेन चैतन्यम् इव अशेषं ज्ञानम् आप्तम् अस्ति इति अध्याहारः करणीयः। सर्वे शब्दाः ज्ञाताः भवन् वा? पठामः तर्हि। अप्यग्रणीर्मन्त्रकृतां ऋषीणाम् कुशाग्रबुद्धे कुशली गुरुस्ते यतस्त्वया ज्ञानमशेषमाप्तम् लोकेन चैतन्यमिवोष्णरश्मेः अपि प्रसन्नेन महर्षिणा त्वं सम्यग् विनीयानुमतो गृहाय कष्टमस्ति वा? सम्यग् विनीयानुमतो गृहाय कालो ह्ययं संक्रमितुं द्वितीयम् सर्वोपकारक्षममाश्रमं ते। पुनः एकवारं वचामि। अपि प्रसन्नेन महर्षिणा त्वं सम्यग् विनीयानुमतो गृहाय कालो ह्ययं संक्रमितुं द्वितीयम् सर्वोपकारक्षममाश्रमं ते। पदविभाग। अपि प्रसन्नेन महर्षिणा त्वं सम्यक् विनीय अनुमतः गृहाय सम्यक् विनीय अनुमतः गृहाय कालः हि अयं संक्रमितुं द्वितीयं सर्वोपकारक्षमम् आश्रमं ते। कौत्सम् उद्दिश्य रघुमहाराजः प्रश्नं पृच्छन् अस्ति। भवतः शिक्षणं सर्वं यथावत् सम्यक् समाप्तम् अस्ति खलु इति पृच्छन् अस्ति। पुरातनकाले
एवं क्रमः आसीत्। ब्रह्मचारी यदा भवति सः उपनीतः भूत्वा गुरुकुलं प्रविशति। गुरुकुले 12 वर्षाणि सामान्यतः, केचन इतोपि अधिकं, तावन्ति वर्षाणि गुरुकुले स्थित्वा सम्यक् अध्ययनं कुर्वन्ति। तस्मिन् समये तु ब्रह्मचर्याश्रमः भवति। आश्रमव्यवस्था अस्माकं पूर्वजानाम् आसीत् किल। यदा अध्ययनं समाप्तं भवति गुरुः तस्मै अनुमतिं ददाति, भवान् गन्तुमर्हति। स्वगृहं गत्वा अन्यकार्याणि कर्तुमर्हति, स्वकीयं गुरुकुलमेव सञ्चालयितुमर्हति, अनुमतिं ददाति। तदनन्तरं सः गृहम् आगत्य तदनन्तरं द्वितीयम् आश्रमं प्रविशति। 4 आश्रमाः अस्माकं संस्कृतौ प्रसिद्धाः: ब्रह्मचर्यं, गार्हस्थ्यं, तथैव वानप्रस्थः, अन्तिमः अस्ति सन्न्यासः इति 4 आश्रमाः। प्राचीनव्यवस्था अस्माकं। सामान्यतः सामान्यव्यवस्था, मनुष्यस्य आयुष्यं सामान्यतः 100 वर्षाणि। अतः पादभागः 25 वर्षाणि यावत् गृहस्थाश्रमे स्थित्वा अध्ययनं करणीयं। तद् 25 वर्षाणि, 25 वर्षाणि, तदनन्तरं 25 वर्षाणि गृहस्थाश्रमं। प्रथमं ब्रह्मचर्यम्, अनन्तरं गृहस्थाश्रमः। तदा विवाहं कृत्वा सुखस्यापि उपभोगः करणीयः, अन्येषाम् आश्रमाणां साहाय्यं करणीयं। तदनन्तरं वानप्रस्थाश्रमः, पत्न्या सहितः एव स वनं गच्छेत्, वने तिष्ठेत्। तदनन्तरम् अन्ते तु सन्न्यासाश्रमः। एवं व्यवस्था आसीत्। पृच्छन्नस्ति इदानीं रघुमहाराजः कौत्सम् उद्दिश्य पृच्छन्नस्ति, भवतः गुरुः अस्ति किल, कः सः? वरतन्तुमहर्षिः। सः भवतः अध्ययनविषये प्रसन्नः अभवत् वा? भवान् सम्यक् अध्ययनं कृतवान् इति सः प्रसन्नः अभवत्। प्रसन्नः भूत्वा भवन्तं सम्यक् विनीय, विनीय इति एकः शब्दः अस्ति। विनीय नाम शिक्षणं दत्त्वा, भवते सम्यक् शिक्षणं दत्त्वा विनीय गृहाय त्वम् अनुमतः वा? अत्र गृहाय नाम गृहस्थाश्रमस्वीकाराय त्वम् अनुमतः वा? गुरुः भवतः अध्ययनविषये सन्तुष्टः भूत्वा भवते सम्यक् शिक्षणं दत्त्वा भवान् इतः परं गृहस्थाश्रमं स्वीकरोतु इति अनुमतिं दत्तवान् वा इति प्रश्नः। प्रसन्नेन गुरुणा महर्षिणा त्वं सम्यक् विनीय गृहाय, गृहाय नाम गृहस्थाश्रमस्वीकाराय अनुमतः वा? त्वम् अनुमतः वा नाम तुभ्यम् अनुमतिं दत्तवान् वा? सः अनुमतिं दत्तवान् वा? इदानीं भवता गृहस्थाश्रमस्वीकारार्थम् अनुमतिः प्राप्ता अस्ति वा इति पृच्छन् अस्ति। प्रथमः प्रश्नः। तर्हि अपि आरम्भे अस्ति चेत् प्रश्नार्थकम् इत्युक्तवान् अस्मि। प्रसन्नेन महर्षिणा त्वं सम्यक् विनीय गृहाय अनुमतः किम्? अपि गृहाय अनुमतः, गृहाय नाम गृहस्थाश्रमस्वीकाराय अनुमतः अस्ति वा? अनन्तरं वदति किमर्थमिति चेत् भवतः इदानीं गृहस्थाश्रमस्वीकाराय योग्यः कालः। अहम् उक्तवान् किल, 25 वर्षाणि प्रायः अतीतानि सन्ति। इदानीं भवतः द्वितीयम् आश्रमं सङ्क्रमितुं, द्वितीयम् आश्रमं प्रति सङ्क्रमणं कर्तुं, प्रथमम् आश्रमं समाप्य द्वितीयम् आश्रमं प्रति गन्तुम् इदानीं भवतः कालः अस्ति,
स च द्वितीयः आश्रमः यः अस्ति सः कीदृशः इति चेत् सर्वोपकारक्षमः आश्रमः। गृहस्थाश्रमः यः अस्ति सः अन्येषां सर्वेषां त्रयाणाम् आश्रमाणामपि आश्रयं ददाति, उपकारं करोति। कश्चन ब्रह्मचारी अस्ति इति चिन्तयतु। ब्रह्मचारी भोजनार्थं कुत्र गच्छेत्? भिक्षां कुर्यात्। कुतः भिक्षा प्राप्तव्या? गृहाणि गत्वा, गृहस्थाश्रमं गत्वा। वानप्रस्थं गच्छति तदानीमपि गृहिणी पार्श्वे एव भवति, तस्य पार्श्वे। अतः वानप्रस्थीनामपि गृहस्थाश्रमः उपकारं करोति, पुनः सन्यासिनामपि उपकारं करोत्येव। अतः गृहस्थाश्रमः सर्वोपकारक्षमः, सर्वेषाम् आश्रमाणाम् अथवा सर्वेषामपि उपकारं कर्तुं क्षमं समर्थं भवति। तस्मात् कारणात् सर्वोपकारक्षमं द्वितीयम् आश्रमं नाम गृहस्थाश्रमं संक्रमितुं तव अयं कालः। कालः नाम योग्यः कालः। तर्हि द्वितीयः प्रश्नः कः इति चेत् सर्वोपकारक्षमं द्वितीयम् आश्रमं संक्रमितुं ते अयं योग्यः कालः। अयं हि योग्यः कालः, एष एव योग्यः कालः। अध्ययनं पूर्णं समाप्तमस्ति, द्वितीयम् आश्रमं प्रवेष्टुं भवान् सन्नद्धः अस्ति, गुरुः तदर्थम् अनुमतिं दत्तवान् अस्ति वा इति पृच्छन् अस्ति। तर्हि अन्वयं पुनः एकवारं वदामि। अपि प्रसन्नेन महर्षिणा सम्यक् विनीय त्वं गृहाय अनुमतः। अनुमतः अनन्तरं प्रश्नचिह्नम् एकं लेखनीयम्। अपि अनुमतः अनन्तरं हि नाम यस्मात् कारणात् यतः सर्वोपकारक्षमं द्वितीयम् आश्रमं संक्रमितुं ते अयं कालः। कालः नाम योग्यः कालः इत्यर्थः। सर्वे शब्दाः ज्ञाताः वा? ज्ञाताः सन्ति चेत् अग्रे गच्छामः। केवलं सन्धिविषये सम्यक् विनीय, सम्यग् विनीय। ककारस्य गकारः आगतः अस्ति, जश्वसन्धिः। विनीय अनुमतः, विनीयानुमतः, सवर्णदीर्घसन्धिः। अनुमतः गृहाय, अनुमतो गृहाय, विसर्गसन्धिः, उकारः गुणः आगतः अस्ति। ह्ययम् एकमस्ति, हि अयं ह्ययम्। अन्यत् सर्वं न वदामि अहं, कालोच्ययं तत्रापि अस्ति, सर्वं भवन्तः जानन्ति। तर्हि पठामः एकवारं, श्लोकं पठामः। अपि प्रसन्नेन महर्षिणा त्वं सम्यग् विनीयानुमतो गृहाय कालोच्ययं संक्रमितुं द्वितीयम् सर्वोपकारक्षममाश्रमं ते